सर्वे भवन्तु सुखिनः सर्वे भद्राणि पश्यन्तु मा कश्चन शान्ति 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 ॐ शान्तिः भवतु शान्तं भुनक्तु सौभाग्यं करवावहै तेजस्विनावर्धितं मा विषादवहै ॐ शान्ति शान्ति शान्तिः ॐ शान्तं मित्र संवरुणः शान्तं भवेत् वर्ज्यमा शान्तं इन्द्र बृहस्पतिः शान्तं विष्णुरुक्रमः मम ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मणि स्वामि दृक्तं वणि स्वामि सत्यं वणि स्वामि भवतु मां भवतु भक्तनाम् ॐ शान्ति शान्ति।